श्री स्वामी समर्थ. जय जय स्वामी समर्थ. श्री दत्त गायत्री मंत्र. ॐ दिगंबराय विद्महे अत्रिपुत्राय धीमहि तन्नो दत्त प्रचोदयात्। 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 ॐ दिगंबराय विद्महे अत्रिपुत्राय धीमहि तन्नो दत्त प्रचोदयात्।
ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। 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 ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्।
ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्।
ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि तन्नः दत्तप्रचोदयात्। ॐ दिगम्बराय विद्महे अत्रिपुत्राय धीमहि